श्रीगुरुभ्यो नमः। अनुस्मृतेश्च अपि च वैनाशिकः सर्वस्य वस्तुनः क्षणिकताम् अभ्युपयन् उपलब्धुरपि क्षणिकताम् अभ्युपेयात्। यः उपलब्धा द्रष्टा पुरुषः आत्मा तस्यापि क्षणिकताम् अवश्यं वदेदेव। न च सा सम्भवति अनुस्मृतेः। अनुस्मृतेः इत्यस्य तत्र स्मृतिः न भवति इति। यदि उपलब्धा अपि क्षणिकः तर्हि संस्कारः कुत्र तिष्ठति? मुक्तावल्यमपि अस्ति इदं स्मृतिर्न भवति, उपपादयितुं न शक्यते। अनुस्मृतेः अनुभवम् उपलब्धिम् अनु उत्पद्यमानं स्मरणमेव अनुस्मृतिः। अनुभवम् उपलब्धिम् अनु उत्पद्यमानम् अनुभवम् अनु उत्पद्यमानं ज्ञानं स्मृतिः। अनुभवानन्तरम् उत्पद्यमानं संस्कारजन्यं ज्ञानं स्मृतिः। तर्हि अनुभवम् उपलब्धिम् अनु उत्पद्यमानं स्मरणमेव अनुस्मृतिः। सा च उपलब्ध्यैककर्तृका सती सम्भवति। उपलब्ध्यैककर्तृका उपलब्धिः यस्य तस्यैव खलु स्मरणं भवति। उपलब्धेः कर्ता यः एवं समानकर्तृकत्वम् अपेक्षते। कर्तृकत्वं नाम ज्ञानकर्ता नाम ज्ञानाश्रयः इत्यर्थः। उपलब्धेः यः आश्रयः आत्मा स एव स्मरणस्यापि आश्रयो भवति। सा च उपलब्ध्यैककर्तृका सती सम्भवति। पुरुषान्तरोपलब्धिविषये पुरुषान्तरस्य स्मृत्यदर्शनात्। पुरुषान्तरस्य या उपलब्धिः तस्याः याः विषयः तस्मिन् विषये पुरुषान्तरस्य स्मृतिः न भवति स्मृत्यदर्शनात्। कथं हि अहम् अधः अद्राक्षम् इदं पश्यामि इति च पूर्वोत्तरनिर्देशिनी एकस्मिन् असति प्रत्ययः स्यात्। पूर्वोत्तरदर्शिनी एकस्मिन् असति प्रत्ययः स्यात्। पूर्वोत्तरयोः द्रष्टा एकः अपेक्षते। अहम् इदं पूर्वम् अद्राक्षम् इत्येवं पूर्वोत्तरयोः द्रष्टा एकः अपेक्षते इति। यदि एकः न भवति इदम् इति अधः अधशब्दः अधः अद्राक्षम् इदं पश्यामि इदानीम् इदं पश्यामि एवं रीत्या पूर्व उत्तरकालावच्छिन्नयोः पूर्व उत्तरकालावच्छिन्नस्य एकस्य इदं प्रत्यभिज्ञा। पूर्वोत्तर उपदर्शिनी पूर्वोत्तरदर्शिनी इत्यस्ति। अस्तु एकस्मिन् असति प्रत्ययः स्यात्। एकः अपेक्षते एकस्मिन् असति एकस्मिन् द्रष्टरि अविद्यमाने एवं न भवति। अपि च दर्शनस्मरणयोः कर्तरि एकस्मिन् प्रत्यक्षः प्रत्यभिज्ञाप्रत्ययः सर्वस्य लोकस्य प्रसिद्धः। अहम् अधः अद्राक्षम् इदं पश्यामि इति। एवञ्च अनुस्मृतेः इत्यस्य सूत्रस्य अर्थद्वयम्। एकं तु स्मरणानुभवतिः अनन्तरं प्रत्यभिज्ञानुभवतिः द्वयमपि तव भवति। द्रष्टा एकः नास्ति तव मते, द्रष्टा क्षणिकः इति। अपि च दर्शनस्मरणयोः कर्तरि एकस्मिन् प्रत्यक्षः प्रत्यभिज्ञाप्रत्ययः सर्वस्य लोकस्य प्रसिद्धः। अहम् अधः अद्राक्षम् इदं पश्यामि इति। यदि हि तयोर्भिन्नः कर्ता स्यात् ततः अहं स्मरामि अद्राक्षीत् अन्यः इति प्रतीयात्। अहं स्मरामि अन्यः अद्राक्षीत् अहं न दृष्टवान् इति स्यात्। न त्वेवं प्रत्ययति कश्चित्। यन्नैवं प्रत्ययः तत्र यत्र एवं प्रत्ययः तत्र स्मरणं तत्र यत्र एवं प्रत्ययः तत्र दर्शनस्मरणयोर्भिन्नमेव कर्तारं सर्वलोकः अवगच्छति। सः दृष्टवान् अहं पश्यामि इत्युक्ते सः अन्यः अहम् अन्यः इत्येव। यत्र एवं प्रत्ययः कथं प्रत्ययः? पूर्वोक्तरीत्या अहं स्मरामि अद्राक्षीद् अन्यः इत्येव भवति। अहमेव दृष्टवान् अहमेव पश्यामि इति न स्यात्। तदेव पूर्वोक्तमेव स्मरामि अहम् अद्राक्षम् इति। इह तु एवं तदेव असौ सः दृष्टवान् अहं स्मरामि एवं नास्ति खलु इति। नास्ति तदेव। इह तु अहमधः अहमद्राक्षम् अहमिति योजनीयम्। अहमधः अद्राक्षम् इति दर्शनस्मरणयोः वैनाशिकः अपि
आत्मानम् एव एकं कर्तारम् अवगच्छति वैनाशिको वा भवतु अन्यो वा भवतु कर्ता एक एव खलु प्रतीयते अहं वैनाशिकः इति कृत्वा मम रीत्या अन्य एव अनुभवः इति वक्तुं न शक्यते एवमेव सर्वेषां प्रतीतिः इह तु अहम् अधः अद्राक्षमिति दर्शनस्मरणयोर्वैनाशिकोऽपि आत्मानमेव एकं कर्तारम् अवगच्छति आत्मानमेव एकं कर्तारम् एकम् आत्मानमेव कर्तारम् आत्मा एव ज्ञानाश्रयत्वेन प्रतीयते सः एकः प्रतीयते सर्वेषां प्रतीतिरेवमेव इति नाहम् इति आत्मनः दर्शनं निर्वृत्तं निह्नुते निराकरोति निह्नुते इत्युक्ते निराकरोति निह्नवः निराकरणम् आच्छादनं न निह्नवो नाम निराकरणमित्येव निषेधः तत् न तथा नास्ति निह्नवः इत्युक्ते निषेधः अपन्नवः निह्नवः तत् किं भवति विद्यमानम् अङ्गीकृत्यैव निषेधं करोति इति कुत्रचित् अपन्नवः इति कश्चन अलङ्कारोऽपि अस्ति सोऽपि एवमेव नाहम् इति आत्मनः दर्शनं निर्वृत्तं निह्नुते एवं कोऽपि न अपलपति इत्यर्थे दर्शनं जातं तद् न अपलपति यथा अग्निः अनुष्णः अप्रकाशः इति वा तर्हि अग्निः अनुष्णः इत्यपि वक्तव्यं त्वया यतः स्वानुभवं त्यजति इति यत्र एवं सति एकस्य दर्शनस्मरणक्षणद्वयसम्बन्धे क्षणिकत्वाभ्युपगमहानि एकस्यैव द्रष्टुः क्षणेपि सम्बन्धो वर्तते स्मरणकालेपि स एव अस्ति इत्युच्यते चेत् तस्य क्षणिकत्वं न भवति क्षणिकत्वं भज्यते तत्र एवं सति एकस्य दर्शनस्मरणक्षणद्वयसम्बन्धे क्षणिकत्वाभ्युपगमहानिः अपरिहार्या वैनाशिकस्य स्यात् तथा अनन्तरम् आत्मनः एव प्रतिपत्तिं प्रत्यभिजानन् एककर्तृकामेव अनन्तराम् इति अस्ति तथा अनन्तराम् आत्मनः एव प्रतिपत्तिम् अग्रे जायमानाम् इति अनन्तराम् सम्यगेव अनन्तराम् आत्मनः एव प्रतिपत्तिं प्रत्यभिजानन् प्रत्यभिज्ञापि जायते खलु ममैव इति मया एव गृहीतं मया एव स्मर्यते इति प्रतिपत्तिं प्रत्यभिजानन् एककर्तृकाम् उत्तमात् आत्मदर्शनात् उत्तमात् उच्छ्वासात् अन्तिम उच्छ्वासपर्यन्तं मरणपर्यन्तम् इति अन्तिम उच्छ्वासपर्यन्तम् अतीताश्च प्रतिपत्तिः आत्मनः आत्मैककर्तृकाः प्रतिसन्धधानः कथं क्षणभङ्गवादी वैनाशिको न अपत्रपेत जन्मनः आत्मैककर्तृकाः प्रतिसन्धधानः आत्मनः एव ममैव एतानि ज्ञानानि उत्पन्नानि इत्येवम् अनुसन्धधानः वर्तते सर्वोऽपि लोकः तर्हि क्षणभङ्गवादी एतन्नास्ति इति वदन् कथं वैनाशिकः न अपत्रपेत लज्जा इत्यर्थः त्रप अपत्रपेत कथं न लज्जेत इत्युक्ते कथं तव लज्जा नास्ति एवं वदतः तव तत्र सः वदिष्यति एवं न तया अस्माकं पद्धतिः नावगता इति अग्रे स यदि ब्रूयात् अस्य समाधानं वदेत् किं वदेत् सादृश्यादेतत् सम्पत्स्यते सादृश्यात् भोः प्रत्यभिज्ञापि भ्रम एव वस्तुगत्या आत्मा एकः नास्ति प्रत्यभिज्ञा कथं जायते इति पृष्टे सादृश्यात् पूर्वस्य क्षणिकस्य आत्मनः विनष्टस्य आत्मनः इदानीं विद्यमानेन आत्मना सह सादृश्यं वर्तते सजातीयम् उत्पाद्य विनश्यति यथा घटोपि क्षणिकः खलु सः उत्तरक्षणे उत्पत्स्यमानं घटं जनयित्वैव पूर्वक्षणः विनश्यति इति मया सिद्धान्तः स्वीक्रियते तदपि कथमिति पूर्वं पृष्टं न सम्भवति इति तदस्तु इदानीं कृत्वा चिन्तया वक्तव्यं
एवञ्च सादृश्यं वर्तते सर्वेषां इति कृत्वा प्रत्यभिज्ञा भवति। सादृश्यं पुरस्कृत्य किं प्रत्यभिज्ञा भ्रमात्मिका प्रत्यभिज्ञा इयम् उपपादयितुं शक्यते। यथा सेयं दीपज्वाला, सेयं दीपज्वाला इत्यत्र सादृश्यकृतः भ्रम एव। वस्तुतस्तु अनेके अग्निकणाः स्फुरन्ति तावदेव इति। स यदि ब्रूयात् सादृश्यात् एतत् सम्पत्स्यत इति तं प्रति ब्रूयात्, तं खण्डयेत्। किं खण्डयेत्? तेन इदं सदृशम् इति द्वयायत्तत्वात् सादृश्यस्य क्षणभङ्गवादिनः सदृशयोर्द्वयोर्वस्तुनोः गृहीतुः एकस्य अभावात् सादृश्यनिमित्तं प्रतिसन्धानम् इति मिथ्याप्रलाप एव स्यात् इति। त्वया इदमपि समाधानं वक्तुं न शक्यते। अग्निज्वालास्थले किं पश्यतु, अग्निकणाः क्षणिकाः सदृशाः प्रवहन्ति, सादृश्यवशात् सेयम् एका अग्निज्वाला इति भ्रमो जायते इति। सत्यं, सम्यक्। कस्य भ्रमः? तव भ्रमः, मम भ्रमः इति वक्तव्यम्। अहं च द्रष्टा सर्वान् अग्निकणान् सदृशान् पश्यन्नेव तिष्ठन्नस्मि। द्रष्टा अहं स्थिरः अस्मि। यदि द्रष्टापि स्थिरः न स्वीक्रियते तर्हि सादृश्यमपि कथम् उपपादयितुं शक्यते? सादृश्यमिति पूर्वोत्तरयोः दृष्टुः खलु सादृश्यं ज्ञानं भवति। पूर्वोत्तरयोः यः दर्शनं करोति सः खलु सादृश्यम् अवगच्छति। अतः तद्विना द्रष्टुरपि अन्यत् सर्वं क्षणिकं भवतु, अन्ततो गत्वा तया अन्यत् सर्वं क्षणिकं, द्रष्टा एकः स्थिरः इति वा स्वीक्रियते चेत् कथञ्चित् अहम् अङ्गीकुर्याम्? तदपि नास्ति। इत्युक्ते कथमिदम् इति तं प्रतिब्रूयात्। तेनेदं सदृशम् इति द्वयायत्तत्वात् सादृश्यस्य तेन इदं सदृशम् इति खलु सादृश्यं। द्वयं तेन इदम् इति, तद्दर्शनम् एतद्दर्शनम् इदानीं सदृशम् इति प्रतीतिर्भवति, अन्यथा न भवति। तर्हि तद्दर्शनस्य एतद्दर्शनस्य च कर्ता एकः अपेक्षते, आत्मा। अतः क्षणिकविज्ञानं क्षणिकात्मवादः असङ्गतः। क्षणिकविज्ञानवादो न, सः अग्रे आगमिष्यति। इदानीं सर्वं क्षणिकम् इति वादः। आत्मा अन्यः आत्मनः किं भवति? आत्मनः ज्ञानस्वरूपत्वं तु अस्मिन्नपि मते अस्ति, परन्तु बाह्यवस्तूनि वर्तन्ते एवं तावदेव। परमाणुपुञ्जरूपाः पदार्थाः बहिः सन्ति इति पक्षः एवम्। आत्मा तु अस्मिन्नपि मते क्षणिकविज्ञानस्वरूप एव। अग्रिममते तु आत्मा क्षणिकविज्ञानस्वरूपः, तादृशक्षणिकविज्ञानमेव विषयः घटपटादयः। इदमेव मुक्तावल्यां खण्डितं, क्षणिकात्मवादः इति। द्वयमपि खण्डितं, परन्तु आत्मवादे मुक्तावल्यां तत्र विज्ञानवाद एव खण्डितः। पुञ्ज अवयवातिरिक्त अवयवी नास्ति इति तु पूर्वमेव खण्डनम् अस्ति, तद् अस्य खण्डनं। तस्मिन्नपि मते आत्मा क्षणिकविज्ञानस्वरूपः, परन्तु विषयास्तु बहिर्वर्तन्ते इति स्वीकृतं। तेन प्रयोजनं नास्ति इति, यतः आत्मा क्षणिकविज्ञानस्वरूपश्चेत् स्थिरः आत्मा नास्ति इति कृत्वा सादृश्यनिमित्तापि प्रत्यभिज्ञा उपपादयितुं न शक्येत। क्षणभङ्गवादिनः सदृशयोर्द्वयोर्वस्तुनोः ग्रहीतुरेकस्य अभावात् सादृश्यनिमित्तं प्रतिसन्धानम् इति मिथ्याप्रलाप एव स्यात्। स्याच्चेत् पूर्वोत्तरयोः क्षणयोः सादृश्यस्य गृहीता एकः। स्याच्चेतत् पूर्वोत्तरयोः क्षणयोः सादृश्यस्य गृहीता एकः। तथा स्याच्चेत्, यदि एकः स्याच्चेत् पूर्वोत्तरयोः गृहीता एकः, पूर्वोत्तरयोः क्षणयोः नाम वस्तुनोः सादृश्यस्य गृहीता कः इति एकः यदि स्यात् तर्हि तथा सति एकस्य क्षणद्वयावस्थानात् क्षणिकत्वप्रतिज्ञा पीड्येत। सर्वं क्षणिकम् इति तु प्रतिज्ञा त्वया न परिपालिता स्यात्। तेन इदं सदृशम् इति प्रत्ययान्तरमेवेदं न पूर्वोत्तरक्षणद्वय ग्रहणम् इति चेत्, इदानीं सः एकं ग्रहणनिमित्तम् इति चेत् तेन इदं सदृशम् इति उच्यते खलु। तेन इदं सदृशम् इति, तेन इदं सदृशम् इति अन्यदेकं ज्ञानं तावदेव। तत्र बहुदुक्तरीत्या पूर्वोत्तरक्षणद्वयग्रहणनिमित्तं ज्ञानान्तरम् इति किमपि नास्ति। ज्ञानान्तरमेव, परन्तु पूर्वं किमुक्तं? पूर्वोत्तरयोः पूर्वस्य उत्तरस्य च एकः गृहीता अपेक्षते।
तदानीं तथा जायमानम् एकं ज्ञानम् इति कृत्वा भवता खण्डनम् उक्तं परन्तु तथा नास्ति भोः मम मते एवं न स्वीक्रियते तेन इदं सदृशम् इति अन्यदेकं ज्ञानं तावदेव अन्यदेकं ज्ञानं तत्र पूर्वोत्तर अवस्थाविषयकत्वं नास्ति न उपपादयितुं शक्यते एवमेव श्रोतव्यं तावदेव उपपादयितुं शक्यते इति नोच्यते खलु तैः किम् उच्यते इति उच्यते तावदेव तेन इदं सदृशमिति प्रत्ययान्तरमेव इदं न पूर्वोत्तरक्षणद्वयग्रहणनिमित्तम् इति चेत् पूर्वोत्तरक्षणद्वय ग्रहणं नापेक्ष्यते अस्य एवमेव तेन इदं सदृशम् इति एकं ज्ञानं जायते तावदेव इति चेत् न तेन इदम् इति भिन्नपदार्थोपादानात् पश्यन्तु तेन इदम् इति आकारः न स्यात् तर्हि भवता किं वक्तव्यं तेनेदं सदृशम् इति यत् ज्ञानं जायते तस्य ज्ञानस्य उत्पत्तिकाले यद्वस्तु वर्तते तद्विषयकम् एकं ज्ञानम् अन्यदेकं ज्ञानान्तरं तावदेव तत्र आकारः न परीक्षणीयः भवता पूर्वोत्तरदर्शननिमित्तत्वादिकं न वक्तव्यम् इति चेत् तथा न आकारः परीक्षणीय एव आकारः कुतो न परीक्षणीयः आकारः यदि परीक्ष्यते तर्हि तेन इदं सदृशम् इति अस्ति तर्हि भिन्नप्रत्ययोपादानात् भिन्नप्रत्ययम् अपेक्षैव इदं जायते भिन्नपदार्थोपादानात् भिन्नं पदार्थद्वयम् आदाय खलु सादृश्यं वर्णनीयं तर्हि भिन्नं पदार्थद्वयं भिन्नपदार्थद्वयविषयकं भिन्नं ज्ञानं सर्वम् अपेक्षते तदा एव सादृश्यप्रतीतिर्भवति भिन्नपदार्थोपादानात् प्रत्ययान्तरमेव चेत् सादृश्यविषयं स्यात् तेन इदं सदृशम् इति वाक्यप्रयोगः अनर्थकः स्यात् तेन इदं सदृशं तेन इदं सदृशम् इति वाक्यप्रयोगः अनर्थकः स्यात् किं तर्हि स्यात् सादृश्यम् इत्येव प्रयोगः प्राप्नुयात् सादृश्यं तत्र सादृश्यं सप्रतियोगिकं प्रतीयते खलु लोके द्वेधा सादृश्यस्य प्रतीतिर्भवति लोके स्वारसिकी प्रतीतिः इत्युक्ते सप्रतियोगिकत्वेनैव तत्प्रतियोगिक एतदनियोगिकसादृश्यम् इत्येव प्रतीयते कदाचित् वयं पदार्थत्वेन रूपेण सादृश्यं निरूपयामः तदानीं सादृश्यम् इति अतिरिक्तपदार्थः अस्ति वा न वा इति विप्रतिपत्तिः सादृश्यम् इत्येव तर्हि तेन इदम् इति नास्ति सादृश्यम् इति तावदेव इदं कथं पदार्थत्वेन प्रतीतिः पदार्थत्वेन रूपेण सादृश्यमिति अतिरिक्तपदार्थः अस्ति वा न वा तत्र अनियोगिप्रतियोगिविवक्षा विशिष्य नास्ति एतावता अनियोगिप्रतियोगिविवक्षारहितमेव किञ्चित् व्यवस्थाप्यते इति न परन्तु तस्मिन् समये किं भवति अनियोगिप्रतियोगि पुरस्सरं प्रतीयमानानां सर्वेषां सादृश्यानां वाचकः कश्चन शब्दः पदार्थत्वेन रूपेण उपस्थापनाय प्रयुक्तः तावदेव सादृश्यम् इति तदानीं भवेत् परन्तु सामान्यतस्तु लोके यदा सादृश्यं प्रतीयते तदा तेन इदं सदृशम् इत्येव सदृशम् इति केवलं प्रतीतिर्न भवति अथवा सादृश्यम् इति वा न भवति त्वया तु अस्मिन् आकारे आदरो न क्रियते तेन इदं सदृशम् इत्यस्मिन् आकारे आदरो न क्रियते मया इति उच्यते चेत् सदृशम् इत्येव प्रतीतिः स्यात् प्रयोगः अपि तथैव स्यात् यदा हि लोकप्रसिद्धपदार्थः परीक्षकैर्न परिगृह्यते तदा स्वपक्षसिद्धिः परपक्षदोषो वा उभयम् अपि उच्यमानं परीक्षकाणाम् आत्मनश्च यथार्थत्वेन न बुद्धिसन्तानम् आरोहति पश्यन्तु यदा लोकप्रसिद्धपदार्थः परीक्षकैः न परिगृह्यते लोकप्रसिद्धपदार्थः लोकप्रसिद्धिम् उल्लङ्घ्य स्वकीयम् अनुभवञ्च अपलप्य यथा कथञ्चित् व्याक्रियते शास्त्रे इति उच्यते चेत् तर्हि किं भवति खण्डनं वा मण्डनं वा सर्वं व्यर्थं भविष्यति इति यदा हि लोकप्रसिद्धपदार्थः परीक्षकैः न परिगृह्यते तदा स्वपक्षसिद्धिः परपक्षदोषो वा उभयमपि उच्यमानं नाम स्वपक्षसाधनाय यत्नः कश्चित् क्रियते परपक्षनिराकरणाय यत्नः क्रियते एतत् सर्वम् उच्यमानं परीक्षकाणाम् आत्मनश्च यथार्थत्वेन न बुद्धिसन्तानम् आरोहति मया क्रियमाणं सम्यक् इति न स्यात् वयमपि मिथ्यात्ववादं वदन्तः वयमपि मिथ्या इत्युक्त्वा एवमेव अग्रे गच्छामः इति न लोकप्रतीतेः व्यवस्थां कृत्वा खलु गच्छामः सर्वं मिथ्या यथा कथञ्चित् भवतु किमर्थं प्रश्नः इति न
क्षमया प्रक्रियां निरूप्य खलु अग्रे गच्छामः। लोके सत्त्वेन प्रतीयते खलु, कथं मिथ्या? तर्हि एवं तत्र अवगन्तव्यम्। अधिष्ठानगतं सत्त्वं प्रतीयते, एवं भवति वा? भवति, लोके दृश्यतां शुक्तिरूप्यभ्रमे। एवञ्च लोकानुसरणं कृत्वैव मिथ्यात्वं व्यवस्थाप्यते, न तु योगानुभवस्तु अस्माकं न परिगणनीयो नास्ति, यथा कथञ्चित् भवतु इति एवं शास्त्रेण न निरूपयितुं शक्यते। शास्त्रकाराणाम् एतत् शोभनं न भवति। एवमेव एषः अर्थः इति निश्चितं यत् तदेव वक्तव्यम्। एवमेव एषोऽर्थः इति निश्चितं यत् तदेव वक्तव्यम्। ततः अन्यदुच्यमानं बहुप्रलापित्वम् आत्मनः केवलं प्रख्यापयेत्। केवलं स्वस्य आत्मनः नाम स्वस्य बहुप्रलापित्वं, बहु किमपि प्रलपति तावदेव। अयं शास्त्रार्थो न स्यात्, शास्त्रवादः इति न स्यात्, तदेव प्रलापित्वमेव स्यात्। न चायं सादृश्यात् संव्यवहारो युक्तः, तद्भावावगमात् तत्सदृशभावान् अनवगमाच्च। तत्र सादृश्यम् अन्ततो गत्वा स्थिरः कश्चन अस्ति इति स्वीक्रियते चेदपि सर्वत्र सादृश्यवशात् प्रत्यभिज्ञा इति न वक्तव्यं। न चायं सादृश्यात् संव्यवहारः इति नैव युक्तं। कुतः न युक्तं? तद्भावावगमात् तत्सदृशभाव अनवगमाच्च। तद्भावावगमात् तत्सदृशभाव अनवगमाच्च। कुत्र? आत्मनि अहम् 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 इति तद्भाव एव खलु अवगम्यते। तत्सदृशः इति अवगम्यते वा? तत्र अग्निज्वालान्यायः विलक्षणः। अग्निज्वालायां किं भवति? यद्यपि सामान्यतः आपाततः दर्शनवेलायाम् अग्निज्वाला एका इति प्रतीयते, परन्तु परीक्षायां क्रियमाणायां वयमेव वदामः खलु, सत्यं बहुदुक्तम्, अनेके कणाः एवं सदृशाः आगच्छन्तः सन्ति इति बहुदुक्तं, सम्यक्। कुतः? एतत् सदृशम् इति यदा अनेके कणाः विशिष्य अस्माभिः परीक्ष्यन्ते सूक्ष्मेक्षिकया, तर्हि सदृशानाम् अनेकेषां कणानां प्रतीतिस्तु जायते। आपाततः दर्शने न जायेत, परन्तु परीक्षायां सत्यां जायते खलु। आत्मानुभवे तु परीक्षायां सत्यामपि न अहम् इत्येव, सदृशः इति न जायते। सादृश्यविषयकज्ञानं नास्ति एव, सर्वथा नास्ति। तदुच्यते तद्भावावगमात् तत्सदृशभाव अनवगमाच्च। सदृशत्वेन प्रतीतिर्नास्ति, तदित्येव, अहम् इत्येव। मत्सदृशः इति न, पूर्वसदृशः इति वा किमपि नास्ति। इत्युक्ते सोऽहम् इत्येव उल्लेखः, तत्सदृशोऽहम् इति न। इति अन्ततो गत्वा स्वांशे आत्मांशे सर्वथा इयं प्रत्यभिज्ञा न अनुभवसिद्धा इति। यत्र अनुभवसिद्धा तत्रापि युक्त्या अस्माभिः निरूपयितुं शक्येत। यदि अनुभव एव सर्वत्र अपेक्षते इति नास्ति, सादृश्यकृतां प्रत्यभिज्ञां व्यवस्थापयितुं युक्त्या यदा निर्णीयते, इदानीम् अग्निकणेषु युक्त्या निर्णीयते खलु, युक्त्या निर्णीयते अनेके कणाः इमे, सोऽयं नदीप्रवाहः इत्यत्र अनेके जलकणाः इमे इति युक्त्या निर्णीतं चेत् तदनन्तरं तदनुसारेण कदाचित् सदृशम् इति प्रतीतिं विनापि सादृश्यनिमित्ता प्रतिभिज्ञा व्यवस्थापयितुं शक्यते, न शक्यते इति न, परन्तु अत्र युक्तिरपि नास्ति आत्मनः विषये। एवं युक्त्या प्रथमतः वक्तव्यं, युक्त्या निरूपणीयं वस्तुगत्या। एवं इदानीं भ्रमत्वं निरूपयितुमपि सामग्री अपेक्षते खलु। एकः द्रष्टा यदि न स्यात् तर्हि भ्रमत्वं निरूपयितुमपि न शक्यते। तत्र सादृश्यविषयकभ्रमः इति वक्तुमपि, भ्रमः इति कृत्वा सर्वं समाहितमिति न, भ्रमोपि कथं जायते? नो चेत् तत्र कोऽपि स्वीकरोति वा तत्? मया मार्गे गजः दृष्टः इत्युच्यते, न गजः न दृष्टः इत्युच्यमाने, तर्हि तथा न, मम गजानुभवः आसीत्। कथं तर्हि भ्रमात्मकः अनुभवो वा? सत्यं भ्रमात्मकः स्यात्, कथं भ्रमो जातः?
इत्युक्ते स्थाणुं दृष्ट्वा गजः इति भ्रमो जातः इत्युक्ते कोऽपि स्वीकरोति वा? तत्र अन्धानां गजदर्शनस्थले स्यात्। सामान्यतः गजसदृशं किञ्चित् दृष्ट्वा भ्रमो जातः इति वक्तुं शक्यते। भ्रमोऽपि सामग्र्या खलु निरूपणीयः, भ्रमसामग्री सम्यक् वक्तव्या। तद्भाव अवगमात् सदृशभाव अनवगमाच्च भवेदपि कदाचित् बाह्यवस्तुनि विप्रलम्भसम्भवात् तेन इदं तत् स्यात् तत् सदृशं वा इति सन्देहः। तदेवेदं वा तेन इदं सदृशमिति वा सादृश्यकृत स एव इदं तदेव इदम् इति भ्रमः स्यात् सादृश्यवशात्। बाह्ये वस्तुनि उपलब्धरि तु न शक्यते, उपलब्धरि। अतः अस्माकं पश्यतु, यदा परस्य खण्डनकाले स्वस्य स्थितिः परीक्षणीया इत्युक्तं खलु, अस्माकमपि दृष्टिसृष्टिवादो वर्तते। दृष्टिसृष्टिवादे बाह्येषु विषयेषु सर्वत्र सादृश्यनिमित्ता प्रत्यभिज्ञा उपपाद्यते, ज्ञातव्यं। बाह्येषु विषयेषु दृष्टिसमकाले सृष्टिः यदा उच्यते तदानीं घटपटादिषु विषयेषु वस्तुगत्या सदृशं सदृशम् इति ज्ञानं नास्ति, तथापि सादृश्यकृता प्रत्यभिज्ञा इति वक्तव्यं। सदृशम् इति आकारं विनापि, सदृशम् इति आकारं विनापि सादृश्यनिमित्ता प्रत्यभिज्ञा भ्रम एव। वस्तुगत्या तत्र घटस्तु स्थिरो नास्ति इति वक्तव्यम् आपतति अस्माकं दृष्टिसृष्टिवादे। परन्तु तदापि क्षणिकत्वं नोक्तं, तत् ज्ञातव्यं। यावत्पर्यन्तम् एकं ज्ञानं तावत्पर्यन्तम् एकः इति, तत्र क्षणिकत्वं नोक्तम्। अस्तु, स्थिरत्वं नोक्तं खलु, परन्तु स्थिरत्वप्रतीतिः कथम् इत्युक्ते भ्रान्त्या प्रत्यभिज्ञा, सादृश्यनिमित्ता प्रत्यभिज्ञा इति वक्तव्यम्। एवं तत्र भामतीकारमते तत्तत् जीवगता अविद्या तत्तत् प्रपञ्चस्य कारणम् इत्युक्तम्। इदानीं त्वया यद्दृष्टं तदेव मयापि इत्यत्र तु सादृश्यकृता प्रत्यभिज्ञा, सादृश्यकृता वा इति वा कथञ्चित् वक्तव्यम्। एवं वक्तव्यमस्ति। तत्र सर्वं बाह्ये विषये अन्ततो गत्वा तत्रापि किं क्रियते, युक्त्या पदार्थभेदं व्यवस्थाप्य अनन्तरं प्रत्यभिज्ञायाः सादृश्यकृतत्वम् उच्यते। परन्तु उभयत्रापि दृष्टिसृष्टिवादो वा भवतु, भामतीकारं मतं वा भवतु, उभयत्रापि द्रष्टुः स्थिरत्वं स्वीकृतं, द्रष्टा एकः स्थिरः स्वीकृतः इति तु विशेषः अस्ति। त्वयापि द्रष्टापि न स्थिरः स्वीक्रियते इति कृत्वा इदम् असङ्गतम्। न सादृश्यं विषयो भवेत्, अन्यथा कथं? उल्लेखो नास्ति, तावदेव। उल्लेखो नास्ति, उल्लेखं विनापि नास्ति अङ्गीक्रियते, सत्यं। तथापि बलवत्या युक्त्या श्रुतिसहकृतया युक्त्या तथा निश्चितम् इति कृत्वा उच्यते, अङ्गीकुर्मः। तत् सोऽपि महान् दोषो न। न युक्त्या पदार्थभेदे निश्चिते सादृश्यकृता प्रत्यभिज्ञा। सादृश्यकृता इत्युक्ते सदृशम् इति ज्ञानं विनापि भवति इत्यर्थः। यथा एतत् सर्वं दृष्टानुसारेण व्यवस्थापयितुं शक्यते। शुक्तौ रजतभ्रमदशायां वस्तुगत्या सादृश्यं तत्र अपेक्षते खलु, परन्तु सादृश्यनिमित्तः भ्रमः इत्येव उच्यते, परन्तु सादृश्यज्ञानपूर्वकः भ्रमो भवति वा? सादृश्यज्ञानम् उत्पन्नं चेत् ततः परं भ्रमो न भवति। सादृश्यकृतो भ्रमः इत्युक्ते सः अर्थः। आम्, अतः सादृश्यकृतो भ्रमः इत्युक्ते सः आकारः नापेक्षते इति सः वदेत्। उपरि कोटिः सा, आकारो नानुभूयते खलु इति एका कोटिः। तदुपरि तेन अवश्यं प्रष्टुं शक्यते। अस्माकं मतमपि उत्थाप्य प्रष्टुं शक्यते, त्वयापि एवमेव वक्तव्यम् इति च सत्यम्, अङ्गीकर्तव्यम्, अङ्गीकुर्मश्च। तथापि द्रष्टरि तु नित्यत्वं स्वीकर्तव्यम्। तत्र इदम् अवगच्छतु, सिद्धौ निर्णीतं। दृष्टिसृष्टिवादेपि अनादिषट्कभिन्ने एव दृष्टिसृष्टिवादः। अनादिषट्कं यदस्ति तद् भिन्ने एव दृष्टिसृष्टिवादः इति। यथा अनादिपदार्थानाम् उत्पत्तिर्नास्ति, विशिष्य वक्तव्यं न। येषां
दृष्टिसमकालीनसृष्टिः इत्युक्ते यस्य सृष्टिप्रसक्ता तस्य खलु अनादिषट्कं तु अविद्या इदानीं नापेक्षते चित् सम्बन्धः आत्मा एतेषां सृष्टिरेव न प्रसक्ता अस्यां दशायां तत्र दृष्टिसृष्टिवादस्य अपेक्षा नास्ति तर्हि एतत् सर्वं किञ्चित् स्वीकृत्यैव अवशिष्टविषये दृश्येषु अन्येषु यत्र सृष्टिप्रसक्ता तत्रैव तद् योजनीयं तदपि कथञ्चित् अस्माभिरपि स्वीक्रियते दृष्टिसृष्टिवादपक्षे द्रष्टुस्तु क्षणिकत्वं त्वया यत् स्वीक्रियते तदपि स्वीकृतं चेत् इतः परं कापि व्यवस्था कर्तुं न शक्यते भवेदपि कदाचित् बाह्यवस्तुनि विप्रलम्भसम्भवात् तेन इदं तत् स्यात् तत् सदृशं वा इति सन्देहः तदेव इदं स्यात् तेन इदं न तदेव इदं स्यात् तत्सदृशं वा इदं तदेव इदं वा तत्सदृशमिदं वा इति सन्देहो भवेत् एवं खलु निर्णयितुं न शक्यते इति इदं तदेव वा अथवा तत्सदृशं वा इति सन्देहो भवति उपलब्धरि तु सन्देहोऽपि न कदाचित् भवति उपलब्धरि सन्देहो भवति वा अहमेव वा अन्यो वा इति न भवति अहमेव वा अन्यो वा इति न भवति वा आत्मांशे न भवति अहं तत्र गतवान् वा न वा एतद् भवति तद् गतवान् वा इत्यत्र सन्देहः अहं तस्मिन् समये तत्र आसं वा इति तद्देशवृत्तित्वांशे सन्देहः न तु मदंशे अहं वा न वा इति सन्देहो न भवति द्रष्टरि सन्देहो न भवति स एवाहं स्यां वा तत्सदृशो वा इति सन्देहो भवति वा स एवाहं वा अथवा तत्सदृशो वा इति सन्देहो न भवति तत्सर्वं न तत्सर्वं सन्देहो न सः न सन्देहः तत्सर्वं केवलं काल्पनिकम् उच्यते अहम् एवं कृतवान् वा कष्टम् इत्यर्थः तस्य एतादृशः सात्विकः अहं किमर्थं तस्मिन् समये कोपं कृतवान् इति उच्यते खलु अहमेव कृतवान् निर्णये एव तत् तस्य भाषाशैली अहं वा एवं कृतवान् इति सन्देहो न सः सर्वम् आलङ्कारिकभाषा तत्र समोहो न कर्तव्यः अहमेव इति निर्णये एव मया एवं कृतम् असङ्गतम् अयुक्तम् इति स्वस्य परितापः प्रदर्श्यते तावदेव सन्देहो न सः स एवाहं स्यां तत्सदृशो वा इति नास्ति य एवाहं पूर्वेद्युरद्राक्षं स एवाहम् अद्य स्मरामि इति निश्चितात् तद्भावोपलम्भात् तस्मात् द्रष्टुः क्षणिकत्वं त्वया कल्प्यमानम् अत्यन्तम् अयुक्तं वर्तते तस्मात् अपि अनुपपन्नः वैनाशिकसमयः वैनाशिकसिद्धान्तः इत्यर्थः तत्र दृश्यांशेऽपि क्षणिकत्वं यत् त्वया उच्यते तद् मया खण्ड्यते एव किमर्थम् इत्युक्ते केवलया युक्त्या त्वया तथा कल्प्यते तदा असङ्गतम् अस्माभिस्तु किमर्थं तत्र दृष्टिसृष्टिवादे कल्पितम् इत्युक्ते श्रुतिमनुसृत्य कल्प्यते प्रबलं किञ्चित् प्रमाणम् अनुसृत्य यदा दृष्टिसृष्टिवादः अङ्गीक्रियते आनीयते तत् युज्यते परन्तु यदा केवलया युक्त्या तथा कल्प्यते तदा युक्तिस्तु अनुभवानुसारिणी खलु कल्पनीया केवला युक्तिः नाम का अनुभवानुसारिणी या अस्माभिः अङ्गीक्रियमाणाः कार्यकारणभावाः एव खलु युक्तयः इत्युच्यन्ते तर्हि अनुभवं सर्वथा अननुसृत्य काचन युक्तिः कल्प्यते इति तु न सङ्गच्छते श्रुतिम् अनुसृत्य कदाचित् अनुभवस्य व्यवस्थापनं कर्तुं बलात् किञ्चित् युक्त्यन्तरम् आनीयते चेदपि तत् सह्यते न तु केवलम् श्रुतिम् अनङ्गीकृत्य त्वया तु श्रुतिर्नाङ्गीक्रियते बुद्धस्य उपदेशः इत्युक्ते तत् पौरुषेयत्वात् स्वतःप्रमाणं न भवति बुद्धः किञ्चित् उपदिष्टवांश्चेत् श्रुतिमूलकतया उपदिष्टवान् वा अनुभवमूलकतया इति प्रष्टव्यं श्रुतिमूलकतया इति वक्तुं त्वया श्रुतिर्नाङ्गीक्रियते अनुभवमूलकतया इति वक्तव्यं तर्हि अनुभवस्तु अन्यादृशः तस्मात् त्वदीय मार्गे स्थित्वा एतादृशं कल्पनम् असङ्गतमेव इति बाह्यविषयेपि बाह्यविषये सादृश्यकृतां प्रत्यभिज्ञां वदन्नपि अद्वैती बौद्धं कथं खण्डयति इत्युक्ते अनया रीत्या
अनेन अभिप्रायेण निर्मूलत्वात् तव तु पक्षे तस्य निर्मूलत्वात् मम तु पक्षे समूलत्वात् अयं भेदः अस्ति इति। एतत्तु तत्र अग्रे तत्र ईश्वरः केवलं निमित्तकारणम् इति पक्षस्य खण्डनम् आगच्छति। तत्र प्रपञ्चस्य अनादित्वकल्पनं दुर्युक्तिः इति खण्डनं क्रियते। प्रपञ्चस्य अनादित्वकल्पनम् अन्धपरम्परा एषा अनादित्वकल्पना इति न अत्र भगवत्पादैः भाष्यकारैः खण्डनं क्रियते नैयायिकस्य संसारस्य अनादित्वकल्पना अन्धपरम्परा इति। तर्हि भवता उपपद्यते चाप्युपलभ्यते च इति तत्र अनादित्वं खलु उक्तं। तत्र तर्हि परस्य कथं खण्डनं क्रियते इत्युक्ते तत्रापि एवमेव अभिप्रायः। मया तु श्रुत्यनुसारेण उच्यते, श्रुतिं तत्र प्रमाणत्वेन उपन्यस्य अनादित्वे श्रुतिरस्ति, केवलया युक्त्या कल्पयामि इति कश्चित् यदि वदेत् तर्हि तं प्रति खण्डनमिदम्। एवं केवल कः तत्र अनादित्वस्य अनुभविता वर्तते, तत्र यः तर्कः प्रदर्श्यते तस्य विषये किञ्चित् विमर्शः अस्ति। तदानीं वदामि किमर्थम् इदानीं तदुक्तम् इत्युक्ते श्रुतिम् अनुसृत्य यत् कल्पनं क्रियते तदेव कल्पनं श्रुतिम् अननुसृत्य कश्चित् करोति चेत् तद् शास्त्रप्रक्रिया न भवति। एवं कर्तव्यं। श्रुत्या उक्तं चेत् पश्यन्तु इदानीम् एतत् वक्तव्यम् अवश्यम्। आधुनिकाः बहवः मिथ्यात्वं प्रकारान्तरेण निरूपयन्ति। जगतः मिथ्यात्वं वैज्ञानिकरीत्यापि सिद्ध्यति। सम्यक् निरूपयन्तु। आधुनिकवैज्ञानिकरीत्यापि जगतः मिथ्यात्वं वयं समर्थयिष्यामः इति तत्र किं कुर्वन्ति, यत् दृश्यते तत् तथा न इति निरूपयितुं तेषाम् आधुनिकविज्ञानमपि तत्र अनुकूलमस्ति। तस्मात् केवलं श्रुत्यनुसारेण वयम् इदं कल्पयामः इति न, विज्ञान अनुसारेण इदं सिद्ध्यति इति उच्यते। सम्यक् इत्येव। तत्र आधुनिकविज्ञानं वा प्राचीनविज्ञानं वा यत्किञ्चित् भवतु, यत् यथा दृश्यते तथा न इति वक्तुं काचन युक्तिरस्ति चेत् अस्माकं सन्तोषः एव ज्ञायते खलु। अङ्गीकुर्मः। परन्तु तेषां तत्र कः अभिमानः दृश्यते, श्रुतेरपेक्षा नास्ति, विज्ञानेनैव इदं सिद्ध्यति इति, तत् अयुक्तं। विज्ञानेन तस्य अधिष्ठानं किम् इति तु तस्य स्वरूपं किं, सत्यज्ञान अनन्तं वा इति निर्णेतुं न शक्यते। एतत् श्रुत्या निर्णीयमाने तत्र अनेकाभिर्युक्तिभिः अस्माभिरुच्यमाने तत् श्रुत्वा ओ अस्माकं सम्प्रदायरीत्यापि इदम् आगच्छति खलु इति तद् उच्यतां। वयं सहकारं कुर्मः, विरोधः नास्ति। परन्तु अस्य अधिष्ठानं किं स्वरूपम् इति तु निरूपयितुं विज्ञानशास्त्रं न उपयुज्यते, तत्र श्रुतिरेव अपेक्षते इत्यपि निरूपयितुं न शक्यते। किमपि शक्यते, केवलम् एवं शून्यवादेपि पर्यवसानं स्यात्, तद्रीत्या किमपि निरूपयितुं न शक्यते, यथावत् निरूपयितुं न शक्यते इति वयमपि वदामः इति। वयमपि वदामश्चेत् भवन्तोपि वदन्तु, तद् अस्माकं मार्गे आगत्य वदन्तु। इतः बहिर्गत्वा उक्त्वा प्रयोजनं नास्ति इति। तेषां निराकरणं न कुर्मः, तद् सहकारी एव। अनिर्वचनीयत्वम् अत्र निरूप्यते खलु एकया रीत्या, तेपि निरूपयन्ति। परन्तु अधिष्ठानं किञ्चित् स्थिरम् अभ्युपगत्य तस्य स्वरूपं निश्चित्य अनन्तरं तत्सर्वं निरूप्यमाणं सत् शोभते, नो चेत् तत् न शोभते। बुद्धस्य अवतारात् प्रागित्युक्ते किञ्चित् तदीयाः पूर्वाचार्याः आसन् इति वदन्ति। परन्तु तत् सा युक्ता प्रक्रिया न भवति। यतोहि बुद्धेन कस्यचित् सकाशे गत्वा पठित्वा इदम् अवगतम् इत्यस्ति वा? तत्र आचार्यपरम्परा सम्प्रदायः इति उच्यते खलु। सम्प्रदायप्राप्तत्वम् इत्यस्य कोऽर्थः, तत्र मूर्तः आचार्यः अपेक्षते। अमूर्तः कश्चन आचार्यः आकाशात् आगत्य उक्तवान् इति न वक्तव्यं। किमर्थं? येन केनापि तद् वक्तुं शक्यते खलु। अहं श्वः उत्थाय अन्यत् किञ्चित् वदामि, कथम् एवम् उच्यते, ह्यः मम रात्रौ स्वप्नदर्शनं जातं, व्यासाचार्यः साक्षादेव आगतः, एवं न सूत्राणां व्याख्यानं प्रकारान्तरेण कर्तव्यम् इति मम उपदेशः प्राप्तः इति मया उच्यमाने कः प्रतिरोधः वर्तते? तस्मात् तत्र अविच्छिन्नपरम्परा इति अपेक्षते। परम्परा विच्छेदे जाते। इदानीं पश्यतु, काचन वेदशाखा उच्छिन्ना, इदानीं भवान् एकं स्वरं तत्र शब्दाः लब्धाः,
स्वकीयरीत्या एकं स्वरं प्रकल्प्य यदि तत्र अहम् इमां शाखां पुनः व्यवस्थापयिष्यामि इति भवान् यदि आरभते एतत् प्रामाणिकं न इति वक्तव्यं भविष्यति खलु। वाक्यानि तु उपलब्धानि, अन्यत्र शब्दानां स्वरस्तु अस्माकं प्रसिद्धः वर्तते, तद्वद् अत्रापि योजयित्वा वक्तुं कदाचित् भवतां कौशलं भवेत्। तथा इमां शाखां पुनः अग्रे अहं कांश्चन शिष्यान् गृहीत्वा व्यवस्थापयिष्यामि इत्युक्ते तत्कुतः सम्प्रदायो न इति स्वीकर्तव्यम् इत्युक्ते तत्र तद् स्वयम् आविष्कृतं तद्। यद्यपि सा परम्परा पूर्वमासीत्, मध्ये विच्छिन्ना खलु, विच्छिन्नस्य पुनरुत्थापनम् इति तु न शक्यते। तस्मात् अविच्छेदेनैव गन्तव्यम्। अस्य शास्त्रस्य प्रवक्ता कश्चित् आसीत् चेदपि तन्मुखात् गृहीत्वा त्वया उच्यते वा? नोच्यते चेत् तत् त्यक्तमेव, तन्नष्टमेव एकम्। अपरञ्च सा परम्परा आसीत् चेदपि सापि परम्परा किं मूला? श्रुतिमूला वा? तर्हि अन्धपरम्परा एव। मया केनचित् अन्धेन उच्यते इदं शुक्लरूपमिति, कथम् अवगतम्? अन्येन अन्धेन उक्तम् इत्येव खलु। अन्येन अन्धेन उक्तं, सोऽपि अन्येन तेनापि अन्य आरम्भे कश्चित् चक्षुष्मान् यदि नास्ति, तम् अन्ततो गत्वा एकः मूलपुरुषः चक्षुषा दृष्ट्वा उक्तवांश्चेत् ततः परं सर्वं स्वीकर्तुं शक्यते। अन्धपरम्परा प्रामाणिकी भवति। मम उपदेष्टा अन्धः, तस्योपदेष्टापि अन्धः, तस्योपदेष्टापि अन्धः, परन्तु मूलपुरुषः कश्चित् चक्षुषा दृष्ट्वा उक्तवान् चेत् तत् स्वीकर्तुं शक्यते। नो चेत् न शक्यते खलु। तद्वत् अस्तु। नासतो दृष्टत्वात् अद्य समापयामि। वेगेन शक्यते, किञ्चिदेव अस्ति, तथा विशेषः कोऽपि नास्ति। न असतः अदृष्टत्वात्। अत्र किमुच्यते? असतः सकाशात् सतः उत्पत्तिर्न भवति इति। नैयायिकानां यः असत्कार्यवादः सः अन्यः। नैयायिकैः किमुच्यते? अविद्यमानम् उत्पद्यते इति। सतः सकाशात् उत्पत्तेः पूर्वम् अविद्यमानम् उत्पद्यते इति। अत्र तु असदेव कारणमिति, असदुपादानकत्वं बौद्धाः वदन्ति, तस्य खण्डनम्। एवम्। इदं किमर्थम् अत्र उच्यते इत्युक्ते अत्र इदानीं पूर्वस्य पदार्थस्य नाशात् उत्तरपदार्थः उत्पद्यते। विनाशपूर्वकम् उत्तरम् उत्पद्यते। पूर्वस्य पदार्थस्य विनाश एव उत्तरोत्पत्तौ कारणम्। आम्, इत एव उपादानम् इति वा या कल्पना तेषां, तत् खण्डनाय इदं सूत्रं। नासतो दृष्टत्वात्। इतश्च अनुपपन्नो वैनाशिकसमयः, यतः स्थिरम् अनुयायी कारणम् अनभ्युपगच्छताम् अभावात् भावोत्पत्तिः इत्येतद् आपद्यते। एवं खलु। स्थिरं यदि कारणं नाभ्युपगम्यते तर्हि पूर्वस्य नाश एव उत्तरस्य कारणं। पूर्वस्य नाशे सत्येव उत्तरम् उत्पद्यते, तर्हि अभावादेव भावस्य उत्पत्तिः इत्येतत् स्वीकर्तव्यं भवति। आम् आम्। दर्शयन्ति च अभावात् भावोत्पत्तिं न अनुपमर्द्य प्रादुर्भावादिति। अभावात् भावोत्पत्तिं ते वदन्ति। इत्युक्ते उत्तरपदार्थोत्पत्तिकाले किम् अनुगच्छति इत्युक्ते पूर्वपदार्थो न अनुगच्छति, पूर्वपदार्थस्य अभावः अनुगच्छति इति वदन्ति। न अनुपमर्द्य प्रादुर्भावात्। पूर्वस्य उपमर्दनं विना उत्तरस्य प्रादुर्भावो न भवति। विनष्टाद्धि किल बीजात् अङ्कुरः उत्पद्यते, तथा विनष्टात् क्षीरात् दधि, मृत्पिण्डाच्च घटः, कूटस्थाच्चेत् कारणात् कार्यम् उत्पद्येत, अविशेषात् सर्वतः उत्पद्येत इति। स्थिरात् कारणात् किञ्चित् कार्यम् उत्पद्येत, तर्हि यस्मात् कस्माच्चित् यत्किञ्चित् उत्पद्येत इति त्वया तर्कः उच्यते। स्थिरत्वं न वक्तव्यम्। स्थिरात् कूटस्थात् चेत् कारणात् कार्यम् उत्पद्येत, अविशेषात् सर्वतः उत्पद्येत इत्येषां तर्कः। एतत् कथम् इत्युक्ते कश्चित् स्थिरपदार्थः कारणम् इति उच्यते। स्थिरः पूर्वमपि अस्ति, किमर्थं पूर्वं नोत्पन्नं? सामग्र्यन्तरसमाधानं नास्ति इति कृत्वा। सामग्र्यन्तरसमाधानं किं करोति? तस्य योग्यताम् उत्पादयति वा? योग्यता आसीत् चेत् किमर्थं नोत्पादयति? सामग्र्यन्तरसमाधानं किं करिष्यति इति तत्र वादः अस्ति। तत् तिष्ठतु इदानीं। क्षणिकता कथं व्यवस्थाप्यते तेन इति तु वक्तव्यं वस्तुगत्या।
सः वादः तस्य अस्ति। सामग्र्यन्तरसमवधानेनैव विलम्बः इति तु नैव निरूपयितुं शक्यते इति। कुतः सामग्री किं करिष्यति तस्य? यः उत्पादयिता एकः पदार्थः उत्पादकः मृत्पिण्डः इति चिन्तयतु। मृत्पिण्डस्य कृते सामग्रीसमवधानं किं करिष्यति? तस्य योग्यताम् उत्पादयति वा अथवा अन्यत् किञ्चित् उत्पादयति वा? योग्यता इति न योग्यताम् उत्पादयति न वक्तव्यं। तर्हि योग्यता पूर्वमेव आसीत्। योग्यता अस्ति चेत् पूर्वमेव किमर्थं न जनयति स्म? योग्यतामात्रं न पर्याप्तं, सामग्रीसमवधानम् अपेक्षते इत्येव पुनः भवताम् उत्तरं। किमर्थमिति? सामग्रीसमवधानं किं करिष्यति? अस्तु, तत्र महान् वादः अस्ति तद्विषये। क्षणिकता कथं व्यवस्थापनीया इत्यत्र चर्चा वर्तते, अनन्तरं वदामि तद्। सर्वदर्शनसङ्ग्रहेपि साररूपेण तेषां वादः सम्यक् लिखितः। क्षणिकत्वे का युक्तिः इति काचन युक्तिरस्ति, तत्र युक्तिरस्ति, नास्ति इति न, परन्तु तत् खण्डयितुमपि शक्यते। विनष्टा कूटस्थात् चेत् कारणात् कार्यम् उत्पद्येत, अविशेषात् सर्वतः उत्पद्येत, सर्वदा उत्पद्येत इति वा, सर्वतः उत्पद्येत इति उभयथापि। तस्मात् अभावग्रस्तेभ्यो बीजादिभ्यः अङ्कुरादीनाम् उत्पद्यमानत्वात् अभावात् भावोत्पत्तिरिति मन्यन्ते। तत्रेदम् उच्यते नासतो दृष्टत्वादिति। न अभावात् भावः उत्पद्यते, यद्यभावात् भावः उत्पद्येत। अभावत्वाविशेषात् कारणविशेषाभ्युपगमः अनर्थकः स्यात्। ज्ञायते खलु? अभावत्वं सर्वत्र विशिष्टम्। अभावः इत्युक्ते अभावे कः विशेषः? एतत् प्रतियोगिकत्वम् अभावे विशेषो न, तत् केवलं व्यवहारे एव उपयुज्यते। अभावस्तु अभावः तावदेव। अभावः इति स्वरूपे कश्चन विशेषो नास्ति। व्यवहाराय व्यावर्तनाय एतत् प्रतियोगिकत्वम् इति। एतत् प्रतियोगिकत्वोपहितं तत्प्रतियोगिकत्वोपहितं तावदेव। अभावः एकरूप एव इति कृत्वा अभावत्वाविशेषात् कारणविशेषाभ्युपगमः अनर्थकः स्यात्। न हि बीजादीनाम् उपमर्दितानां यः अभावः तस्य अभावस्य शशविषाणादीनाञ्च निस्वभावत्वात्। अपि च भवन्मते एतत् प्रतियोगिकत्वकृतविशेषः इति न वक्तव्यं। कुतः? भवता अभावः शशशृङ्गतुल्यः इत्युक्तं, तत्र विशेषणसम्बन्धोऽपि न भवति। एतत् प्रतियोगिकत्वम् इति विशेषणं न योजनीयं, कुतः असत्त्वम् अपगच्छति। अतः असत्त्वं च स्वीकृतं भवता। सर्वम् एवं श्रोतव्यं तावदेव। तत्र एवम् एतत् तस्य मतमेव, मतं यस्य तत्र खण्ड्यमानं मतमेव अत्यन्तं दुर्घटं चेत् तत्र खण्डनेपि तावदेव स्वारस्यं भवति। किमपि सः किं वदति इत्यपि तेन न ज्ञायते इति स्थिते असम्बद्धप्रलापी खलु। तर्हि खण्डनमपि एवमेव, श्रुत्वा अग्रे गन्तव्यं तावदेव। न हि बीजादीनाम् उपमर्दितानां यः अभावः तस्य अभावस्य शशविषाणादीनाञ्च निस्वभावत्वाविशेषात्। अभावत्वे कश्चित् विशेषोऽस्ति, येन बीजादेव अङ्कुरो जायते, क्षीरादेव दधि इत्येवं जातीयः कारणविशेषाभ्युपगमः अर्थवान् स्यात्। नैव न भवति इत्यर्थः। निर्विशेषस्य तु अभावस्य कारणत्वाभ्युपगमे शशविषाणादिभ्यः अपि अङ्कुरादयो जायेरन् न चैवं दृश्यते। यदि पुनरभावस्यापि विशेषः अभ्युपगम्यते, अभावस्यापि कश्चित् विशेषः अस्ति इति उच्यते, अभ्युपगम्येत। उत्पलादीनामिव नीलत्वादिः, नीलम् उत्पलम्, उत्पलस्य नीलत्वं विशेषः इतिवत्। ततः विशेषवत्वादेव अभावस्य भावत्वम् उत्पलादिवत् प्रसज्येत, नाम असत्त्वं न स्यात्। भवता असत्त्वम् इत्यभिप्रायेण अभावत्वम् इत्युच्यते, तन्न स्यात्, भावत्वमेव स्यात्। अभावे न कोऽपि विशेषः सम्भवति इति। यदि पुनः अभावस्यापि विशेषः अभ्युपगम्येत उत्पलादीनामिव नीलत्वादिः, ततः विशेषवत्वादेव अभावस्य भावत्वम् उत्पलादिवत् प्रसज्येत। नापि अभावः कस्यचित् उत्पत्तिहेतुः स्यात्। अपि च युक्त्यन्तरम् अभावः कस्यचित् उत्पत्तिहेतुः न भवति। अभावः न उत्पत्तिहेतुः स्यात्। अभावत्वादेव शशविषाणादिवत्। अभावाच्च भावोत्पत्तौ अभावान्वितमेव सर्वं कार्यं स्यात्। पश्यन्तु, अभावस्य अभावात् भावोत्पत्तौ अभावोपादानकत्वम्, अभाव एव भावस्य उपादानमित्युच्यते चेत् अभावत्वेन कार्यं प्रतीयेत, न तु भावत्वेन इत्येव प्रतीयेत, इत्येव प्रतीतिः स्यात्। सदिति प्रतीतिर्न स्यात्। अभावाच्च भावोत्पत्तौ अभावान्वितमेव सर्वं कार्यं स्यात्, न चैवं दृश्यते। सर्वस्य च वस्तुनः स्वेन स्वेन रूपेण
भावात्मना एव उपलभ्यमानत्वात् न च मृदन्विताः शरावादयः भावाः तन्त्वादिविकाराः केनचित् अभ्युपगम्यन्ते। मृदन्विताः शरावादयः भावाः तन्त्वादिविकाराः केनचित् अभावान्वितः न अभ्युपगम्यन्ते। अन्योपादानकाः अपि न अभ्युपगम्यन्ते। तदुपरक्तप्रतीतिर्नास्ति इति कृत्वैव। एवञ्च यदि अभावोपरक्तप्रतीतिर्नास्ति तर्हि अभावोपादानकत्वं न वक्तव्यं। न च मृदन्विता तज्जातं मृद्विकारानेव तु मृदन्वितान् भावान् लोकः प्रत्येति। मृद्विकारानेव तु मृदन्वितान् प्रत्येति न तु तन्तुविकारान्। यत्तूक्तं स्वरूपोपमर्दमन्तरेण कस्यचित् कूटस्थस्य वस्तुनः कारणत्वानुपपत्तेः अभावात् भावोत्पत्तिर्भवितुमर्हति इति तद्दुरुक्तं। पश्यतु, स्वरूपकारणस्य उपमर्दं विना कार्यस्य उत्पत्तिर्न भवति खलु, मया सम्यगेव खलु उक्तम् इति सः पृच्छति। अन्ततो गत्वा निमित्तत्वं वा वक्तव्यम् इति। उपादानत्वं नास्ति चेत् मास्तु, निमित्तत्वं वा वक्तव्यं, कारणस्य उपमर्दं विना कार्यस्य उत्पत्तिर्भवति वा इति। तत् दुरुक्तं। कुतः? स्थिरस्वभावानामेव सुवर्णादीनां प्रत्यभिज्ञायमानानां रुचकादिकार्यकारणभावदर्शनात्। तत्र सः किं चिन्तितवान्? अंकुरस्य नाशे सत्येव, बीजस्य नाशे सत्येव अंकुरो जायते। तत्र मृत्पिण्डस्यापि पिण्डभावः नष्टश्चेदेव खलु घटभावः जायते। पिण्डरूपेण स्थितं सत् घटो भवति वा? तर्हि पिण्डरूपेण स्थितस्य नाशः घटरूपेण उत्पत्तिः इति वक्तव्यं। तर्हि पूर्वस्य उपमर्दनं विना तथैव स्थितं चेत् घटो भवति वा? न भवति इति। तत्र किं वक्तव्यं? सत्यं तत्तु जायते, तस्य कोऽर्थः? पूर्वं पिण्डः इत्यपि अन्यः अवयवी नाम अन्यः इत्युक्ते तस्यैव अवस्थान्तरं तत्। पिण्डत्वेन रूपेण तस्य उपादानत्वं नास्ति। येन रूपेण उपादानत्वं तेन रूपेण अनुगमनं वक्तव्यं। पिण्डरूपेण मृदः उपादानत्वं नास्ति, अत एव मृत्पिण्डो घटः इति प्रतीतिरपि नास्ति। मृद्घटः इति तु अस्ति। तर्हि येन रूपेण उपादानत्वं तेन रूपेण अनुगतिर्वक्तव्या एव। अभावस्य तु केनापि रूपेण उपादानत्वं वक्तुं न शक्यते। अभावे विद्यमानं कम् अंशं कस्य अंशस्य अनुगतिः भवति? कस्यापि अंशस्य न भवति। अतः अभाव उपादानकत्वं न वक्तुं शक्यते। तज्जन्यत्वमपि तत् पश्यतु, तद्दुरुक्तं। स्थिरस्वभावानामेव सुवर्णादीनां प्रत्यभिज्ञायमानानां रुचकादिकार्यकारणभावदर्शनात्। स्थिररूपेण स्थितानामेव सुवर्णादीनां कारणत्वं दृश्यते। येष्वपि बीजादिषु स्वरूपोपमर्दो लक्ष्यते तेष्वपि न तेष्वपि असौ उपमर्द्यमाना पूर्वावस्था उत्तरावस्थाया कारणम् अभ्युपगम्यते। पश्यतु, उपमर्द्यमाना या पूर्वावस्था सा उत्तरावस्थाया कारणमिति नाभ्युपगम्यते। इदमेव मया पूर्वमुक्तं। मृत्पिण्डात् घटः उत्पद्यते, तत्र उपमृद्यमाना या पूर्वावस्था पिण्डावस्था, सा पिण्डावस्थात्वेन रूपेण उपादानं न, मृत्वेन उपादानम्। एवञ्च उपमृद्यमानरूपावच्छेदेन उपमृद्यमानरूपावच्छेदेन तस्य उपादानत्वं नास्ति। येन रूपेण उपादानत्वं तेन रूपेण उपमर्दनं नास्ति। अंकुरस्य बीजस्य अंकुरं प्रति उपादानत्वम् उपमर्द्यमानरूपविशिष्टरूपेण न, किन्तु तत्र सूक्ष्मरूपेण किञ्चित् तत्र अस्ति इति, तेन तद् अनुवर्तते एव, तत्तु अवश्यम् अनुवर्तते। तदेव उक्तं। येष्वपि बीजादिषु स्वरूपम् उपमर्दो लक्ष्यते। सत्यं, स्वरूपस्य पूर्वं विद्यमानस्य स्वरूपस्य कश्चित् भावः उपमर्द्यते, अङ्गीकुर्मः। मृत्पिण्डस्यापि उपमर्द्यते। तथापि न असौ उपमर्द्यमाना पूर्वावस्था उत्तरावस्थाया कारणम् अभ्युपगम्यते। अनुपमृद्यमानानाम् एव अनुयायिनां बीजाद्यवयवानां अंकुरादिकारणभावाभ्युपगमात्। बीजस्य ये सूक्ष्माः अवयवाः ते एव अंकुरभावं प्राप्नुवन्ति, ते च अवयवाः अनुवर्तन्ते एव। तस्मात् असद्भ्यः शशविषाणादिभ्यः सदुत्पत्त्यदर्शनात् सद्भ्यश्च सुवर्णादिभ्यः सदुत्पत्तिदर्शन
सदुत्पत्ति अदर्शनात् सुवर्णादिभ्यः सदुत्पत्ति दर्शनात् पूर्वम् अदर्शनात् असद्भ्यः शशविषाणादिभ्यः सदुत्पत्ति अदर्शनात् सद्भ्यश्च सुवर्णादिभ्यः सदुत्पत्ति दर्शनात् अनुपपन्नोऽयम् अभावात् भावोत्पत्त्यभ्युपगमः अपि च कुत्रापि तिष्ठति इति नास्ति तिष्ठति इति किमर्थं न वक्तुं शक्यते भूतले तिष्ठतु भूतले संयोगेन तिष्ठति उपादाने कथं तिष्ठति उपादाने स्थितिर्वक्तव्या न शक्यते तद् दोषः एव अपि च चतुर्भिश्चैताः उत्पद्यन्ते परमाणुभ्यश्च भूतभौतिकलक्षणः समुदायः उत्पद्यते इत्यभ्युपगम्य पुनरभावात् भावोत्पत्तिं कल्पयद्भिः अभ्युपगतम् अपह्नुवानैः वैनाशिकैः सर्वो लोकः आकुलीक्रियते इति सर्वो लोकः वञ्च्यते भवता इत्येव चतुर्भिश्चित्तचैताः उत्पद्यन्ते परमाणुभ्यश्च भूतभौतिकलक्षणः समुदायः उत्पद्यते इत्यभ्युपगम्य तत्र कथम् अभ्युपगतम् अभावात् भावोत्पत्तिरिति नोक्तं पुनः पृष्ठे इदानीं किं वदति पुनरभावात् भावोत्पत्तिः इदानीम् उच्यते भावोत्पत्तिं कल्पयद्भिः अभ्युपगतम् अपह्नुवानैः अभ्युपगतम् इत्यस्ति अत्र भवतु अभ्युपगतं वा अभ्युपगमं वा परित्यजद्भिः भवद्भिः सर्वो लोकः आकुलीक्रियते सर्वो लोको नाम युष्माकं शिष्याः वञ्च्यन्ते इत्येव अस्माकं तु किमपि नास्ति अस्माभिः न श्रूयते खलु सः उपदेशः अतः ये उपदेशं शृण्वन्ति तेषां वञ्चनमेव क्रियते सर्वो लोकः आकुलीक्रियते उदासीनानामपि चैवं सिद्धिः यदि च अभावात् भावोत्पत्तिरभ्युपगम्येत एवं सति उदासीनानाम् अनीहमानानामपि जनानाम् अभिमतसिद्धिः स्यात् अभावस्य सुलभत्वात् ये न इच्छन् यदि अभावात् भावोत्पत्तिरभ्युपगम्येत तर्हि उदासीनानामपि कार्यसिद्धिर्भवेत् इति तावदेव उदासीनानामपि चैवं सिद्धिः किमपि कर्तव्यं नास्ति अभावादेव स्वयमेव भावोत्पत्तिर्भवेत् इति एतावदेव खण्डनम् उदासीनानामपि लोके किमपि कार्यम् अकुर्वतामपि फलसिद्धिः स्यात् इत्येव अर्थः यदि च अभावात् भावोत्पत्तिरभ्युपगम्येत एवं सति उदासीनानाम् अनीहमानानामपि जनानाम् अनीहमानानाम् अनिच्छतां यः यत्कार्यं नेच्छति तदर्थं यत्नं च न करोति तस्यापि सिद्ध्यति इति अभावस्य सर्वत्र सुलभत्वात् कृषीवलस्य क्षेत्रकर्मणि अप्रयतमानस्यापि सस्यनिष्पत्तिः स्यात् कुलालस्य च मृत्संस्क्रियायाम् अप्रयतमानस्यापि अमत्रोत्पत्तिः अमत्रं नाम पात्रम् इत्यर्थः अमत्रोत्पत्तिः तन्तुवायस्यापि तन्तून् अतन्वानस्यापि तन्वानस्येव वस्त्रलाभः स्यात् स्वर्गापवर्गयोश्च न कश्चित् कथञ्चित् समीहेत तत्रापि इच्छामि नैव उत्पद्यते इति कोऽपि न समीहेत न चैतत् युज्यते अभ्युपगम्यते वा केनचित् तस्मात् अपि अनुपपन्नः अयम् अभावात् भावोत्पत्त्यभ्युपगमः अधिकरणं समाप्तम् अत्र वस्तुगत्या भाष्यकारैः सूत्रकारैर्वा तत्र किं कृतं साक्षादेव खण्डनमेव आरब्धं तेषाम् एवं पदार्थाः वर्तन्ते इत्युक्त्वा साक्षात् खण्डनम् आरब्धम् अत्र कश्चित् पूर्वपक्षः सम्यक् कर्तव्यः अस्ति सः भाष्यकारैः न अनूदितः केन कारणेन न जानामि व्याख्याकाराः करिष्यन्ति इति वक्त्वा स्यात् वस्तुगत्या क्षणिकत्वसमर्थनप्रक्रिया काचन ज्ञातव्या अस्ति सा अस्ति तेषां तत्र किञ्चित् स्वारस्यमपि अस्ति यद्यपि तत् खण्डयितुं शक्यते परन्तु तत्र वादस्तु समीचीनः अस्ति समीचीनो नाम किञ्चित् दूरं श्रोतुं शक्यते तत् सम्यक् अस्ति खलु इति एका प्रतीतिर्भवति क्षणिकत्वसमर्थनप्रक्रिया कया युक्त्या क्षणिकत्वं समर्थितम् इति तु ज्ञातव्यम् अस्माभिः तत्
स्वातन्त्र्येणैव पठनीयम् अत्र तु भाष्ये नास्ति व्याख्यानादिषु वर्तते